सूर्य कवचम। प्रेमीजनों, यह सूर्य कवच हर प्रकार से मनुष्य के जीवन में कवच का कार्य करता है। यानी यह सूर्य कवच इसे सुनने वाले का हर प्रकार से सुरक्षा करता है। भगवान सूर्य देव को प्रणाम करके ध्यान पूर्वक सूर्य कवच सुनिए और हो सके तो साथ साथ इसका पाठ भी करिए। ओम सूर्याय नमः। घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम्। आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः। वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः। कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः। उरुः पातु गृहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः। स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा। आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला। मित्रयन्तोद्भवतंस्तं तिरस्कर्तु ददक्षमः। विरोधिनस्तु सर्वत्र तदाचरण तत्परः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितम्। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम्। सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम्। तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः। सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा। सघृणी सूर्य आदित्य स्तपन् सविता रवि। कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति सुपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा। अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां
सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः। वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः। कुच्छिं दीनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः। उरुः पातु गृहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः। स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा। आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला। मित्रयन्तोद्भवतस्तं तिरस्कर्तु ददक्षमः। विरोधिनस्तु सर्वत्र तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम्। सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम्। तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः। सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा। सघृणी सूर्यादित्य स्तपन् सविता रवि। कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा। अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः।
घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिं दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवतंस्तं तिरस्कर्तु ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे
स्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः। वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः। कुच्छिं दीनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः। उरुः पातु गृहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः। स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा। आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला। मित्रयन्तोद्भवतंस्तं तिरस्कर्तुं ददक्षमः। विरोधिनस्तु सर्वत्र तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते। सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम्। सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम्। तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः। सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा। सघृणी सूर्यादित्य स्तपन् सविता रवि। कर्मसाक्षी दिनमणि मित्रो भानुर्विभुर्हरिः। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा। अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम्। आदित्यः पातु नेत्रे द्वे स्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु
धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः, जिह्वान् पातु विभावसुः। वक्त्रं पातु सहस्रांशु, चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च, पृष्ठं पातु प्रभाकरः। कुच्छिं दीनमणिः पातु, मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं, मेकटिं पात्वराग्रणिः। उरुः पातु गृहपतिः, जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु, गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे, पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं, कवचं धारयेत् सुधिः। स दीर्घायुष्मदा भोगी, स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके, त्रये श्रीसूर्यवर्मणा। आवृत्तं पुरुषं दुष्टुं, सक्ता भयविह्वला। मित्रयन्तोद्भवतंस्तं, तिरस्कर्तुं ददक्षमः। विरोधिनस्तु सर्वत्र, तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं, मारकस्त्विह दह्यते। सूर्येति सूर्यराजेति, मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं, शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं, सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु, तस्य स्यादखिलं वशम्। सदा गदाधरस्यापि, छेत्तुं किञ्च तदक्षयम्। तस्य हस्ते च सर्वापि, सिद्धिप्रत्ययदायिनिः। सुखस्वपे यदा सुरः, स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त, समक्षं हृदये मुदा। सघृणी सूर्यादित्य, स्तपन् सविता रवि। कर्मसाक्षी दिनमणि, मित्रो भानुर्विभुर्हरिः। द्वादशैतानि नामानि, त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति, सुपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा, सन्मन्त्रपद्धतिं। विज्ञायाष्टाक्षरीमेतां, ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं, मन्त्रवन्दोत्पयेत् तथा। अमन्दविदुषः पुंसो, दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां, सुलभं पुण्यजीविनां। य इदं पठते भक्त्या, शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं, शक्यं वर्षकोटिभिः। घृणिर्मे शीर्षकं पातु, सूर्य पातु ललाटकम्। आदित्यः पातु नेत्रे द्वे, श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु, पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु, धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः, जिह्वान् पातु विभावसुः।
वक्त्रं पातु सहस्रांशु, चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च, पृष्ठं पातु प्रभाकरः। कुच्छिन्दीनमणिः पातु, मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं, मेकटिं पात्वराग्रणिः। उरुः पातु गृहपतिः, जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु, गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे, पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं, कवचं धारयेत् सुधिः। स दीर्घायुष्मदा भोगी, स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके, त्रये श्रीसूर्यवर्मणा। आवृत्तं पुरुषं दुष्टुं, सक्ता भयविह्वला। मित्रयन्तोद्भवतस्तं, तिरस्कर्तुं ददक्षमः। विरोधिनस्तु सर्वत्र, तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं, मारकस्त्विह दह्यते। सूर्येति सूर्यराजेति, मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं, शाश्वतं सुखमश्नुते। सर्वोन्नतगुणाधारं, सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु, तस्य स्यादखिलं वशम्। सदा गदाधरस्यापि, छेत्तुं किञ्च तदक्षयम्। तस्य हस्ते च सर्वापि, सिद्धिप्रत्ययदायिनिः। सुखस्वपे यदा सुरः, स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त, समक्षं हृदये मुदा। सघृणी सूर्यादित्य, स्तपन् सविता रवि। कर्मसाक्षी दिनमणि, मित्रो भानुर्विभुर्हरिः। द्वादशैतानि नामानि, त्रिसन्ध्यं यः पठेन्नरः। तस्य मृत्युभयं नास्ति, सुपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा, सन्मन्त्रपद्धतिं। विज्ञायाष्टाक्षरीमेतां, ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं, मन्त्रवन्दोत्पयेत् तथा। अमन्दविदुषः पुंसो, दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां, सुलभं पुण्यजीविनां। य इदं पठते भक्त्या, शृणुयाद्वा समाहितः। तस्य पुण्यफलं वक्तुं, शक्यं वर्षकोटिभिः। घृणिर्मे शीर्षकं पातु, सूर्य पातु ललाटकम्। आदित्यः पातु नेत्रे द्वे, श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु, पातु गण्डस्थले रविः। पातुत्तरोष्ठमुष्टांशु, धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः, जिह्वान् पातु विभावसुः। वक्त्रं पातु सहस्रांशु, चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च,
पृष्ठं पातु प्रभाकरः, कुच्छिं दीनमणिः पातु, मध्यं पातु प्रजेश्वरः। मेकटिं पात्वराग्रणिः, मेकटिं पात्वराग्रणिः, उरुः पातु गृहपतिः, जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु, गुल्फो पातु प्रभाकरः, मार्ताण्डः पातु पादौ मे, पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः, स दीर्घायुष्मदा भोगी, स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा, आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला। मित्रयन्तोद्भवतस्तं तिरस्कर्तुं ददक्षमः, विरोधिनस्तु सर्वत्र तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते, सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते, सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं, सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम्। तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः, सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा, स गृणी सूर्यादित्य स्तपन् सविता रवि। कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः, द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, तस्य मृत्युभयं नास्ति, सुपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं, विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा। अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु, दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः, तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। घृणिर्मे शीर्षकं पातु, सूर्य पातु ललाटकम्, आदित्यः पातु नेत्रे द्वे, श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु, पातु गण्डस्थले रविः, पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः, जिह्वान् पातु विभावसुः, वक्त्रं पातु सहस्रांशु, चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च, पृष्ठं पातु प्रभाकरः, कुच्छिं दीनमणिः पातु, मध्यं पातु प्रजेश्वरः।
पात्वं शूलामलिनाभिं मे कटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवतस्तं तिरस्कर्तु ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किंच तदक्षयं तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनीः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मे कटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः
जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवतंस्तं तिरस्कर्तुं ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः कुच्छिन्दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः उरुः पातु गृहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः
इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते। धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला। मित्रयन्तोद्भवतस्तं तिरस्कर्तुं ददक्षमः विरोधिनस्तु सर्वत्र तदाचरणतत्परः। दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन्। पुमान् प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं। कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किंच तदक्षयम्। तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनीः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान्। याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा स गृणी सूर्य आदित्य स्तपन् सविता रवि। कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजयी भवेत्। द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओंकारादि जपेत् कृति। मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु। दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां। य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः। घृणिर्मे शीर्षकं पातु सूर्य पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः। नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्टांशु धरोष्ठमहर्पतिः। दन्तान् पातु जगच्चक्षुः जिह्वान् पातु विभावसुः वक्त्रं पातु सहस्रांशु चिम्बुकं पातु शङ्करः। पार्श्वे पातु पतङ्गश्च पृष्ठं पातु प्रभाकरः। कुच्छिं दीनमणिः पातु मध्यं पातु प्रजेश्वरः। पात्वं शूलामलिनाभिं मेकटिं पात्वराग्रणिः। उरुः पातु गृहपतिः जानुनी पातु सर्वगः। जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः। मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः। इदम् आदित्यनामाख्यं कवचं धारयेत् सुधिः स दीर्घायुष्मदा भोगी स्थिरसम्पद्विजायते।
धर्मसञ्चारिणो लोके त्रये श्रीसूर्यवर्मणा आवृत्तं पुरुषं दुष्टुं सक्ता भयविह्वला मित्रयन्तोद्भवतंस्तं तिरस्कर्तो ददक्षमः विरोधिनस्तु सर्वत्र तदाचरण तत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्त्विह दह्यते सूर्येति सूर्यराजेति मित्रेति सुमना स्मरन् पुमान् प्राप्नुया दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्येणा सुप्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेत्तुं किंच तदक्षयम् तस्य हस्ते च सर्वापि सिद्धिप्रत्ययदायिनीः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सगृणी सूर्यादित्य स्तपन् सविता रवि कर्म साक्षी दिनमणि मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युभयं नास्ति सुपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वा सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेतां ओङ्कारादि जपेत् कृति मन्त्रात्मकमिदं वर्मं मन्त्रवन्दोत्पयेत् तथा अमन्दविदुषः पुंसो दातुं तद्दुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः।